ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ. ಪ್ರದೋಷವು ಶಿವದೇವರ ಪ್ರಿಯ ದಿನ ಮತ್ತು ಶಿವದೇವರನ್ನು ಸೋಮವಾರದ ದಿನ ಆರಾಧಿಸಬೇಕು. ಹಾಗಾಗಿ ಸೋಮ ಪ್ರದೋಷದ ಈ ದಿನ ನಾವು ಶ್ರೀ ಶಿವದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ 3 ಹೊತ್ತು ಆದಷ್ಟು ಹೆಚ್ಚು ಬಾರಿ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಮಹಾಶೋಕ ನಾಶವಾಗುತ್ತದೆ, ಮಹಾರೋಗ ನಿವಾರಣೆಯಾಗುತ್ತದೆ, ಋಣಭಾರ ಕಡಿಮೆಯಾಗುತ್ತದೆ, ಪಾಪಗಳು ನಾಶವಾಗುತ್ತವೆ ಮತ್ತು ಶಿವಪಾರ್ವತಿಯರ ಕೃಪೆ ದೊರೆಯುತ್ತದೆ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ನರದೌರ್ಬಲ್ಯ ಇರುವವರು ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ. ಸೀಬೆಹಣ್ಣನ್ನು ಆಗಿಂದ ಆಗ ಸೇವಿಸುತ್ತಿದ್ದರೆ ನರದೌರ್ಬಲ್ಯವು ದೂರವಾಗುತ್ತದೆ ಮತ್ತು ನರಗಳಿಗೆ ಶಕ್ತಿಯು ಬರುತ್ತದೆ, ಶರೀರಕ್ಕೆ ಪೌಷ್ಟಿಕಾಂಶವು ದೊರೆಯುತ್ತದೆ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಕಾಪಾಡಿ ಶಿವದೇವರೇ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ. ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारापरीतस्य दह्यमानस्य कर्मभिः। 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 महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारापरीतस्य दह्यमानस्य कर्मभिः।